पश्यामः एव प्रारम्भिके समये प्रश्नः अस्ति विशेष आवश्यकतायुक्तबालकानां कृते सर्वश्रेष्ठविकल्पः अस्ति। विशेषबालकाः विशेष आवश्यकयुक्तबालकाः इत्युक्ते किञ्चित् अवगच्छन्तु एव। विशेषः के भवन्ति? ये किञ्चित् दिव्याङ्गश्रेणीभूताः भवन्ति अथवा मन्दश्रेणीभुक्ताः भवन्ति, ते भवन्ति विशेष आवश्यकताछात्राः। तेषां कृते कीदृशः विकल्पः नाम तेषां कृते कीदृशः कक्षा आवश्यकी भवति? पृथक् कक्षा, समावेशी कक्षा, अभिभावकानां सहयोगः सर्वे। पश्यामः चेत् तत्र समुचितविकल्पः भवति। विशेष आवश्यकताबालकानां कृते पश्यामः चेत् समुचित नाम व्यवस्था भवति, समुचितकक्षा व्यवस्था भवति समावेशी कक्षा। समावेशी कक्षायां वयं नाम छात्रान् एव विशेष आवश्यकताबालकानां कृते वयं व्यवस्थां कर्तुं शक्नुमः एव। समावेशी कक्षा इत्युक्ते तत्र नाम सर्वे छात्राः तत्र पठन्ति एव, सर्वेषां कृते व्यवस्था भवति। दिव्याङ्गश्रेणीछात्राणां कृते व्यवस्था अस्ति, अन्येषां कृते अपि व्यवस्था अपि अस्ति। सम्यक् उत्तरम् अत्र भवति समावेशी कक्षा इति। परवर्ती प्रश्नं पश्यन्तु। उपचारात्मकशब्दः उद्धृतः सम्बन्धितो वा अस्ति। यत् एकः शब्दः अस्ति अस्माकं संस्कृतक्षेत्रे, संस्कृतमनोविज्ञानक्षेत्रे उपचारात्मक इति। उपचारात्मक निदानात्मक, निदानात्मक शिक्षा, उपचारात्मक उपचारणम् इति अस्ति एव पदं। तत् पदं केन सह सम्बन्धितः अस्ति? जन्तुविज्ञानेन सह, औषधशास्त्रेण सह, वनस्पतिशास्त्रेण सह, कोड्पिन् सह। पश्यामः चेत् अत्र समुचितविकल्पः भवति औषधीयशास्त्रेण सह एव उपचारात्मकशब्दः सम्बन्धितः भवति। यथा वैद्यक्षेत्रे औषधक्षेत्रे एव भवति एव, यदा ज्वरः भवति तस्य उपचारं भवति, यदा शिरोवेदना भवति तस्य उपचारं भवति। यथा उपचार इति शब्दः नाम साक्षात् एव औषधीयशास्त्रेण सह सम्बन्धितः भवति। तत्समुचितविकल्पः अत्र औषधीयशास्त्रम् इति भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। तृतीयप्रश्नः अस्ति पद्यशिक्षणस्य प्रमुखः अङ्गः अस्ति। पद्यशिक्षणस्य प्रमुखः अङ्गः किम् अस्ति? पठनबोधः, शब्दार्थबोधः, सरलार्थबोधः, भावार्थबोधः। पद्यशिक्षणस्य यदि पश्यामः चेत् अस्माकं मुख्यं लक्ष्यं भवति रसस्वादनम् एव। इत्युक्ते पद्ये यत् किमपि रसम् आगच्छति तस्य आह्लादप्राप्ति, तस्य ज्ञानप्राप्ति एव अस्माकं तत्र मूलं लक्ष्यं भवति। अतः पद्यशिक्षणस्य प्रमुख अङ्गः यदि पश्यामः चेत् अत्र समुचितविकल्पः भवति भावबोधः इति। यतोहि पठनबोधः तु सर्वत्र लक्ष्यं भवति। पठामः चेत् तस्य अर्थबोधः भवितव्यमेव। गद्ये, एकाङ्किका मध्ये सर्वत्र एतद् आवश्यकम् अस्ति। शब्दार्थबोधः गद्यशिक्षणे मुख्यं लक्ष्यं भवति, सरलार्थबोधः अपि गद्यशिक्षणस्य भवति। किन्तु भावार्थबोधः भावज्ञानम् आवश्यकं भवति पद्यशिक्षणे। अतः समुचितविकल्पः अत्र भवति एव भावार्थबोधः इति। परवर्ती प्रश्नं पश्यन्तु। भाषा मुख्यरूपेण भवति। भाषा अस्माकं मुख्यरूपेण कुत्र भवति? मौखिकी, लिखिता, दृश्य, लेखा, चित्रात्मिका इति चत्वारि विकल्पाः सन्ति। मौखिकी अस्ति, लिखिता अस्ति, दृश्य अस्ति, लेखा, चित्रात्मिका अस्ति। भाषा सम्पर्के जानन्ति एव सर्वे। भाषा द्विधा भवति, कुत्रचित् त्रिधा अपि वदन्ति। प्रारम्भिकरूपं भाषया साङ्केतिकं भवति, पुनश्च मौखिकम्, अनन्तरं लिखितं भवति एव। साङ्केतिकं यतोहि पश्यन्तु लघुबालाः सन्ति, ते सङ्केतद्वारा सूचयन्ति भाषाम्। इत्युक्ते यथा लघुशिशवः सन्ति, यथा बुभुक्षा भवति अथवा लघुशङ्का अथवा गुरुशङ्का आगच्छति तदा ते क्रन्दनं कुर्वन्ति, तदेव वर्तते तेषां सङ्केतम् इति उच्यते एव। तदुपरान्तं ततः पूर्वमपि यदा जनाः भाषायाः प्रयोगमपि न ज्ञातवन्तः आसन् तस्मिन् काले अपि साङ्केतिकभाषायाः प्रयोगः आसीत्। अतः प्रथमं रूपं भवति साङ्केतिका, तदुपरान्तं यदि पश्यामः चेत् भाषा मुख्यरूपेण भवति मौखिकरूपेण। भारते यावत् भाषाः सन्ति तेषु अधिकाधिकभाषा मौखिकरूपेण एव वर्तते। अतः भाषा मुख्यरूपेण अत्र भवति मौखिकरूपेण इति। न तु लिखित न तु दृश्य। लिखितरूपेण भवति, संशयः नास्ति। दृश्यात्मिका अपि भवति। दृश्यात्मिका इत्युक्ते लिखितात्मका भवति। लेखा, चित्रात्मिका एतदपि लिखितरूपं भवति। एवं लिखितरूपं प्रायः समागच्छति, किन्तु पश्यामः चेत् भाषा मुख्यतः मौखिकरूपेण एव भवति। परवर्ती प्रश्नं पश्यन्तु। वस्तुनिष्ठपरीक्षायाः प्रकाराः भवन्ति। बहुसमाधानप्रश्नाः, रिक्तस्थानं पूरणं, सत्यासत्यनिर्णयः, उपयुक्ताः सर्वे। पश्यामः चेत् तत्र सम्यक् विकल्पः भवति उपयुक्ताः सर्वे इति। यतोहि वस्तुनिष्ठप्रश्नः इत्युक्ते तत्र मल्टिपुल् चाय्स् समागच्छति, रिक्तस्थानं पूरणं समागच्छति, बहुसमाधानप्रश्नः अपि तत्र भवति एव। नाम चत्वारि विकल्पाः सन्ति, तत्र एकं चयनं करणीयम्, एतदपि भवति। सत्यासत्यनिर्णयः इत्युक्ते ट्रू फाल्स् एतत् चयनार्थमपि वदति। अतः पश्यामः चेत् तत्र सम्यक् विकल्पः भवति उपयुक्ताः सर्वे इति। एते सर्वे एव वस्तुनिष्ठपरीक्षायाः प्रकाराः भवन्ति एव।
परवर्ती प्रश्नं पश्यन्तु। अधोलिखितेषु किं बालानां भाषाय अधिग्रहणे अधिकं सहायकं भवेत्? नाम अधोलिखितेषु बालानां भाषायाः अधिग्रहणक्षेत्रे अधिकं सहायकं कः भवति? गृहस्य वातावरणं यत्र अधिकं भाषयितुं बालाय अनुमतिः न दीयते चेत् कथं भाषायाः विकासः भवति? यतः अशुद्धं भवति एव। गृहे परिसरे च ज्येष्ठानां वार्तालापस्य श्रवणं, गृहे एव ज्येष्ठानां वार्तालापम् अधिकं श्रवणम्, एतदपि नास्ति। ज्येष्ठानां वार्तालापं शृणुमः चेत् केवलं ग्रहणं भवति, अत्र अभिव्यक्तिः नास्ति एव। शुद्धानाम् उच्चारितशब्दानां वाक्यानां वा पुनः पुनः अभ्यासः कर्तुं बालेभ्यः निर्देशः, इत्युक्ते यत्किमपि अस्ति तस्य अभ्यासाय आदेशः एतदपि न भवति। प्रथमत्रयः न भवति चेत् चतुर्थः तु निश्चयेन भवति। तथा विकल्पम् एकवारं पश्यन्तु। अन्ये बालैः सह क्रीडा, सम्यक् एव। अन्ये बालैः सह यदि वयम् अधिकं क्रीडामः तेन किं भवति? नाम भाषा अधिगमः भवति। नाम तत्र अन्यैः साकं वार्तालापं कर्तुं नाम अवकाशः भवति, अवसरः लभ्यते। तस्य अवसरस्य सदुपयोगः बालः करोति एव। अनेन एव भाषा ग्रहणम् अधिकं भवति, अभिव्यक्तिः करोति, ग्रहणं करोति। अतः सम्यक् विकल्पः अत्र भवति अन्ये बालैः सह क्रीडा इति। परवर्ती प्रश्नं पश्यामः। संस्कृतशिक्षणमूल्याङ्कनस्य साधनभूताः सन्ति। संस्कृतशिक्षणमूल्याङ्कनस्य साधनभूतः का अस्ति? बुद्धिपरीक्षा, अभिरुचिपरीक्षा, आसक्तिपरीक्षा, उपयुक्ताः सर्वे। संस्कृतशिक्षणमूल्याङ्कनस्य साधनभूतः इति प्रश्नं करोति एव। पश्यामः चेत् अत्र मित्राणि समुचितम् उत्तरं भवति। नाम बुद्धिपरीक्षा अपि भवति, छात्राणां कियत् ज्ञानमस्ति ज्ञानात्मककौशलस्य मापनार्थं बुद्धिपरीक्षा आवश्यकी अस्ति। अभिरुचिपरीक्षा, तेषां कुत्र कस्मिन् क्षेत्रे तेषां रुचिः अस्ति एतद् ज्ञातुमपि अभिरुचिपरीक्षा अपि आवश्यकी अस्ति, अतः एतदपि आवश्यकं भवति। आसक्तिः, तेषां कस्मिन् क्षेत्रे आसक्तिः अस्ति एतदपि ज्ञातुमपि परीक्षा भवति, मूल्याङ्कनं भवति। यदि परीक्षायाः आकलनं भवति केवलं ज्ञानात्मककौशलस्य मापनार्थं, किन्तु मूल्याङ्कनं कुर्मः चेत् तत्र अभिरुचिः आगच्छति, आसक्तिः आगच्छति, सर्वे आगच्छन्ति। अतः समुचितविकल्पः अत्र पश्यामः चेत् उपयुक्ताः सर्वाः इति भवति। अन्ये अपि स्वस्य उत्तराणि अपि तत्र कामेण्ट् बाक्स् मध्ये लिखन्तु, येन वयं जानीमः कः कियत् अङ्कान् आनयति इत्यादि विषये अपि। परवर्ती प्रश्नः। गद्यशिक्षणस्य विधिः अस्ति निगमनविधिः, उद्बोधनविधिः, आगमनविधिः, सूत्रविधिः। अत्यन्तसरलः प्रश्नः एव, शिक्षणपद्धतिसम्पर्कात् अस्ति। निगमनविधिः इत्युक्ते अवरोहपद्धतिः व्याकरणशिक्षादानाय चलति। आगमनविधिः इत्युक्ते भवति आरोहपद्धतिः, एतदपि व्याकरणशिक्षादाने प्रचलति। सूत्रविधिः इत्युक्ते उच्यते परोक्षविधिः, एतत्तु भवति पद्यशिक्षादानक्षेत्रे प्रयोगः भवति। अतः सम्यक् उत्तरं यदि अत्र पश्यामः चेत् अत्र समुचितविकल्पः भवति एव उद्बोधनविधिः इति। गद्यशिक्षणस्य विधिः भवति उद्बोधनविधिः एव। सम्यक् विकल्पः अत्र द्वितीयः भवति एव। परवर्ती प्रश्नं पश्यन्तु। भाषा अध्यापनार्थम् अन्तिमप्रयत्नः अस्ति। अन्तिमप्रयत्नः किम् अस्ति इत्युक्ते अन्तिमप्रयत्नात् अन्तिमं कौशलम् इति अवगच्छन्तु एव। भाषणं, लेखनं, वाचनं, श्रवणम्। अत्यन्तसरलः प्रश्नः अस्ति एव। एतस्मात् सरलं प्रश्नम् इतोपि नास्ति एव। अतः सम्यक् उत्तरं यदि अत्र पश्यामः चेत् तत्र लेखनमेव भवति। भाषाशिक्षणाय अथवा भाषा अध्यापनार्थम् अन्तिमं प्रयत्नः, अन्तिमप्रयत्नः इत्युक्ते अन्तिमं कौशलं भवति लेखनम् इति। परवर्ती प्रश्नं पश्यामः। लेखनस्य प्रथमं सोपानम् अस्ति। लेखनकौशलं जानीमः एव, भाषाशिक्षणस्य अन्तिमं कौशलं भवति। लेखनकौशलस्य अन्तिमं सोपानं किम् अस्ति इति पृच्छति। मार्गदर्शितलेखनम्, एतदन्ते आगच्छति। मार्गदर्शनं यत्र भवति अशुद्धम् अभवत्, इदानीं मार्गदर्शनं भवति, यत् अन्तिमे एतद् भवति प्रायः। प्रगतलेखनं तदुपरान्ते आगच्छति। नाम शुद्धलेखनं यद् भवति, प्रगतलेखनं, प्रगतगणः यथा अस्ति, दक्षाः सन्ति, दक्षलेखनं भवति। मुक्तलेखनम्, अत्र कस्यचित् बाधा नास्ति, अत्र सम्यक् विकल्पः भवति एव संयतलेखनं। संयत इत्युक्ते कंट्रोल् कृत्वा यद् लेखनं भवति, नाम शुद्धम् अभवत् अथवा अशुद्धम् अभवत् एतेषु विषयेषु विचिन्त्य यद् लेखनं चलति तदेव भवति संयतलेखनम् इति। अतः सम्यक् विकल्पः अत्र भवति संयतलेखनम् इति। परवर्ती प्रश्नं प्रति गच्छामः। कण्ठस्थीकरणम् आवश्यकम् अस्ति। कण्ठस्थीकरणं प्रक्रिया वा कण्ठस्थीकरणप्रक्रिया किमर्थम् आवश्यकं? नाट्यशिक्षण आवश्यकं, कथाशिक्षण आवश्यकं, व्याकरणशिक्षण आवश्यकं, गद्यशिक्षण आवश्यकं। कण्ठस्थीकरणस्य आवश्यकता कस्मिन् क्षेत्रे भवति इति प्रश्नं करोति एव। समुचितं विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। कण्ठस्थीकरणम् आवश्यकम् अस्ति एव व्याकरणशिक्षणे। यतोहि व्याकरणशिक्षणे पद्धतिद्वयमेव अस्ति। एकमस्ति आगमनम्, अन्यमेकमस्ति
निगमनं पद्धति इति क्षम्यताम् अत्र अभवत् एव अन्यमेकमस्ति निगमनं पद्धति इति अतः उभयत्र किं भवति निगमनपद्धतिमध्ये प्रारम्भिकेषु नियमः आगच्छति अत्र अन्ते नियमः आगच्छति अतः नियमानाम् अभ्यासकरणं कण्ठस्थीकरणम् अत्यन्तम् आवश्यकम् अतः समुचितविकल्पः अत्र यदि पश्यामः चेत् अत्र समुचितविकल्पः भवति निगमन किं खलु व्याकरणशिक्षणे कण्ठस्थीकरणम् अत्यन्तम् आवश्यकं भवति एव परवर्ती प्रश्नं प्रति गच्छामः श्रवणं पठनं चैव श्रवणं पुनश्च पठनम् एतद्द्वयं किम् अस्ति एव अत्र तु पूर्वमेव टीका भवतेव ग्रहणात्मककौशलम् अभिव्यक्त्यात्मककौशले रुच्युत्पादनकौशले श्रवणं पठनम् एतद्वयं किं वर्तते यदि पश्यामः चेत् एतत् अत्र सम्यक् उत्तरं भवति ग्रहणात्मककौशलं पश्यन्तु श्रवणं चलति अस्माकम् इत्युक्ते तत्र भाषाग्रहणं भवति यथा भाषाशिक्षणस्य प्रथमं कौशलं भवति श्रवणद्वारा छात्रः भाषां स्वीकरोति एव भाषाम् अधिगच्छति एव ग्रहणं करोति पुनश्च पठनद्वारा अपि भाषाग्रहणं भवति अतः सम्यक् विकल्पः अत्र ग्रहणात्मककौशलद्वारा भाषाग्रहणं भवति एव अतः ग्रहणात्मककौशलम् इत्युक्ते श्रवणं पुनश्च पाठनं वा पठनमेव भवति पाठनं तु नास्ति पठनमेव भवति त्रयोदशप्रश्नः अस्ति एव पाठ्यपुस्तकनिर्मातारः वृत्तपत्रपत्रिकादि मूललेखेभ्यः कथाः पाठान् कविताः वर्णनानि समाहृत्य पाठ्यपुस्तकेषु नियोजयन्ति किमर्थं भवन्तः यदि पश्यन्ति चेत् बहुषु पुस्तकेषु आर्टिकल्तः इत्युक्ते संवादपत्रतः भवतु अथवा मेगाजिन्तः भवतु तेषु स्थानेषु किं कुर्वन्ति नाम लघु लेखमेव स्वीकृत्य आनीय संस्थापयन्ति संस्कृतक्षेत्रे एतस्य विरलः प्रयोगः भवति किन्तु अन्यभाषाक्षेत्रे एतस्य प्रयोगः अधिकाधिकः भवति तस्य कारणं किमस्ति इति अत्र पृच्छति एव तेषु विश्वसनीया स्वाभाविकी च भाषा विद्यते पुनश्च पाठ्यपुस्तकनिर्मातृभ्यः तानि रोचन्ते अथवा अभ्यासप्रश्नानां निर्माणे तेषाम् उपयोगिता भवति तानि पठनार्थम् उपयोगिनी भवन्ति समुचितम् उत्तरं समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव किमर्थं पाठ्यपुस्तकनिर्मातारः एतादृशी व्यवस्थां कुर्वन्ति पश्यामः चेत् तस्य समुचितं कारणं भवति तेषु विश्वसनीया स्वाभाविकी च भाषा विद्यते संशयः नास्ति नाम पश्यामः चेत् अतः पश्यन्तु पुस्तकेषु नाम विषयः भवति प्राय उत्कलभाषायाः पुस्तकानि द्रष्टुम् अर्हन्ति भवन्तः तत्र तथैव प्रायः व्यवस्था एव भवति एव नाम कस्माचित् नाम वृत्तपत्रेषु भवतु अथवा कस्यचित् नाम अधिवेशनस्य वृत्तं भवतु एवम् अपि विषयः स्थापयन्ति तस्य कारणं किम् अस्ति नाम तत्र यः विषयः अस्ति तत् छात्रोपयोगी अस्ति तत्रापि या भाषा अस्ति सा भाषा अपि सर्वासां कृते उपयोगी भवति यथा संवादपत्रेषु यत् आर्टिकल् प्रकाशितं भवति तत्र सर्वेषां कृते यथा उपयोगी भविष्यति तदर्थमेव ते प्रकाशनं कुर्वन्ति सर्वे यथा पठितुम् अर्हन्ति सर्वे यथा तस्य अर्थम् अवगन्तुम् अर्हन्ति तदर्थं तस्य निर्माणं भवति अतः सम्यक् विकल्पः अत्र भवति प्रथमः विकल्पः एव तेषु विश्वसनीया स्वाभाविकी च भाषा विद्यते इति परवर्ती प्रश्नं पश्यन्तु विद्यालयभाषा शिक्षानीति इति ज्ञायते विद्यालयस्य या शिक्षानीतिः अस्ति तत् किम् इति ज्ञायते बहुभाषी शिक्षायां भाषा इति मातृभाषा आधारित बहुभाषावाद इति त्रिभाषासूत्रम् इति विद्यालय शिक्षानीति प्रचलित सा शिक्षानीति किम् इति उच्यते समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव अत्र सम्यक् उत्तरं भवति त्रिभाषासूत्रम् इति यतोहि विद्यालये बहुभाषिककक्षा भवति न तु शिक्षानीतिः चलति विद्यालयेषु नाम विविधाः भाषाः पाठयिष्यन्ति तथा नियमः नास्ति बहुभाषीयकक्षा भवितुम् अर्हति किन्तु तत्र त्रिभाषासूत्रमेव प्रचलति शिक्षायां भाषा इति शिक्षामध्ये भाषां योजयन्ति न एतदपि नास्ति एव अथवा मातृभाषा आधारित बहुभाषावाद मातृभाषाम् आधारं कृत्वा बहु अधिकाधिकभाषां पाठयन्ति एतदपि नास्ति विद्यालये शिक्षानीतिः यदि पश्यामः चेत् तत्र समुचितविकल्पः भवति एव नाम त्रिभाषासूत्रम् इति त्रिभाषासूत्रमेव विद्यालयस्तरे चलति एव नाम विद्यालयस्तरे इत्युक्ते त्रिभाषासूत्रं कुतः पर्यन्तं प्रचलति प्रथमतः अष्टमीपर्यन्तं चालयन्ति एव प्रथमिति तु न वदामि पञ्चमीतः अष्टमीपर्यन्तमेव त्रिभाषासूत्रं प्रचलयन्ति एव न तु ततोऽधिक ततो न्यूना एव भवतु परवर्ती प्रश्नं पश्यामः छात्राणां भाषादक्षतायाः परीक्षणं कर्तुं शिक्षिका तत्स्थानं रिक्तस्थानं पूरयितुं छात्रान् निर्दिशति एकं प्रश्नपत्रं प्रस्तौति तान् प्रश्नान् सा प्रत्येकं पञ्चमं पदं प्रत्याहृत्य एकं परिच्छेदं ददाति एवं पञ्चमम् एवं प्रकारकः परीक्षाविधिः ज्ञायते इत्युक्ते नाम एतस्मिन् विषये अहं पूर्वं बहुवारमपि बोधितवान् एतादृशपरीक्षा
यथा एकम् आर्टिकल् भवति इत्युक्ते एकम् अनुच्छेदः भवति, पेसेज् भवति, पेसेज् मध्ये नाम एकं वाक्यमस्ति, तत्र एकं रिक्तस्थानमस्ति, पुनश्च एक नाम अर्धवाक्यमस्ति, तत्र पुनश्च एकं वाक्यमस्ति, नाम रिक्तस्थानमस्ति। एवं प्रकारेण वाक्यं रिक्तस्थानम् एवं व्यवस्था कीदृशी परीक्षा इति उच्यते, तत् प्रश्नं करोति। नाम अवबोधपूर्वकपठनं इत्युक्ते रीडिङ्ग् कम्प्रेशन्, पुनश्च शब्दज्ञानपरीक्षा अथवा शून्यस्थानं पूरणं, क्लोस् परीक्षा इति। शून्यस्थानं पूरणं किमिति भवन्तः वक्तुम् अर्हन्ति इत्युक्ते अत्र सामान्य उदाहरणं दर्शयामि। एतत् सम्पूर्णं वाक्यं भवति, अत्र केवलं रिक्तस्थानम् अस्ति चेत् तदेव भवति शून्यस्थानम् इति। शून्यस्थानस्य इति परिभाषाम् अवगच्छन्तु। इत्युक्ते सम्पूर्णं वाक्यम् अनन्तरम् एकं रिक्तस्थानं, पुनश्च एकं वाक्यं, पुनश्च रिक्तस्थानम् इत्युक्ते क्रियापदम् अथवा कर्मपदम् अथवा कर्तृपदं वाक्यस्य अन्ते भवति चेत् तदेव उच्यते, न तु एतदस्ति एवं भवति एव। प्रत्येक रिक्तस्थानम् एतद् रिक्तस्थानं भवति, एतद् रिक्तस्थानं शून्यस्थानपूरणम् एतद् आगच्छति। किन्तु अत्र सम्यक् उत्तरं पश्यन्तु, अत्र सम्यक् उत्तरं भवति क्लोस् टेस्ट् इति। क्लोस् टेस्ट् मध्ये कीदृशः प्रश्नः भवन्ति, सम्पूर्ण अनुच्छेदं भवति, अत्र एकं शून्यस्थानं, पुनश्च अनुच्छेदस्य एकं वाक्यं, पुनश्च नाम शून्यस्थानम्, एवं प्रकारेण एवं यद् नाम परीक्षा प्रचलति सा परीक्षा उच्यते एव क्लोस् टेस्ट् इति। एतादृशी परीक्षा उच्यते क्लोस् टेस्ट् इति। परवर्ती प्रश्नं पश्यन्तु, 17 प्रश्नः अस्ति एव, क्षम्यतां 16 प्रश्नः एव। शिक्षकः एकं पाठं स्वगत्या पठति, विद्यार्थिनः समूहेषु विभज्य मुख्यबिन्दून् आदाय पाठस्य पुनः निर्माणं कुर्वन्ति, एवंविधं कार्यम् उच्यते। एवंविधं कार्यम् अस्ति श्रुतलेखः, व्याकरणश्रुतलेखः, कार्यस्य पुनर्लेखनं, पारस्परिकश्रुतलेखः इति। समुचितम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र अहं सामान्यरूपेण वदामि। श्रुतलेख इत्युक्ते डिटेक्शन् भवति, इत्युक्ते लेखति एव, श्रुतलेखनं श्रुतलेख एतत् न भवति। यतोहि अत्र शिक्षकः स्वगत्या पाठं पाठितवान्, इदानीं समूहेषु विभज्य कार्यं प्रचलति, सामूहिककार्यं प्रचलति, इदानीं शिक्षकः न वदति, अतः छात्राः श्रवणं न कुर्वन्ति, अतः अयं विकल्पः न भवति एव अत्र। पुनश्च सम्यक् उत्तरं पश्यामः चेत् तत्र समुचितविकल्पः भवति व्याकरणश्रुतलेखः इति। किञ्चित् अग्रे अवबोधयामि एव। कार्यस्य पुनर्लेखनं, कार्यस्य पुनर्लेखनं कदा वक्तुं शक्नोमि, यदा सम्पूर्णं सत्रं नाम सम्पूर्णं पाठं शिक्षकः वदति, पुनश्च तदेव लेखितुं वदति, तदेव भवति कार्यस्य पुनर्लेखनं। यथा एकम् अनुच्छेदं भवन्तः लिखितवन्तः, पुनश्च तदेव अनुच्छेदं लेखितुं यदि शिक्षकः आदिशति, तदेव उच्यते कार्यस्य पुनर्लेखनं, पुनश्च तत् कार्यम्, अतः अयं विकल्पः अपि न भवति। पारस्परिकश्रुतलेखः नाम डिस्कशन् कृत्वा यदि लिखन्ति, नाम छात्रः तत्र छात्रप्रमुखः भवति एव, छात्रः वदति अनन्तरं शिक्षकाः लिखन्ति अथवा छात्राः लिखन्ति, अथवा छात्रेषु केचन वदन्ति, समूहेषु विभज्य केचन छात्राः वदन्ति, अन्ये छात्राः लिखन्ति, एषा अस्ति वा? नास्ति, एतदपि नास्ति। सम्यक् विकल्पः अत्र भवति व्याकरणश्रुतलेखः इति। व्याकरणश्रुतलेखमध्ये किं भवति, अत्र शिक्षकः सम्पाठ्य गच्छति एव, नाम अनन्तरं छात्रान् समूहेषु विभाजनं करोति, तत्र छात्राः उपविश्य एव चर्चां कृत्वा लिखन्ति। तत् सम्यक् विकल्पः व्याकरणश्रुतलेखः इति भवति एव। परवर्ती प्रश्नं पश्यन्तु। प्रथमभाषाविकासः साधारणतः ज्ञायते अधिगम इति अथवा अधिग्रहण इति। प्रथमभाषाविकासः भवति अधिग्रहणद्वारा भाषाविकासः, नाम ग्रहणप्रारम्भिकसमये आगच्छति खलु, तदेव उच्यते अधिग्रहणम् इति। अतः सम्यक् विकल्पः अत्र भवति अधिग्रहणम् इति। अधिगम अन्ते भवति एव, किन्तु सम्यक् विकल्पः इति पश्यामः चेत् अत्र समुचितविकल्पः भवति अधिग्रहणम् इति एव। परवर्ती प्रश्नं पश्यामः। अधिग्रहणद्वारा एव भाषाग्रहणं भवति। परवर्ती प्रश्नं पश्यामः। विद्यार्थिभ्यः एकस्य भाषायाः परिचयार्थं कथमः मार्गः न समुचितः? भाषायाः परिचयनिमित्तं कः मार्गः न समुचितः? इदानीं पश्यन्तु, यदि पश्यामः चेत् अत्र सम्यक् विकल्पः भवति अत्यन्त अनुप्रास कविताभिगीतैः च, नाम विद्यार्थीनाम् एकस्य भाषा परिचयनिमित्तम्। इदानीं पश्यन्तु, तेलुगुभाषया परिचयं कारयितुम् अहम् इच्छामि, अतः अहं किं करोमि, तेलुगुगीतं गायामि अथवा कवितां श्रावयामि। तेन किं भवतः नाम तेलुगुभाषाज्ञानं भवितुम् अर्हति वा? तत्र भवन्तः चिन्तयति तेलुगु भवितुम् अर्हति, मराठी भवितुम् अर्हति, अथवा अन्यं किमपि भवितुम् अर्हति एव। भवन्तः परिचयः कदाचित् न भविष्यति। अहं सस्वरं गायामि, भवन्तः अपि सानन्दम् अपि करताडनम् अपि करिष्यन्ति। अतः सम्यक् शब्दः लघुवाक्ये च, यदि लघुशब्दः अथवा वाक्यं वदामि तेन अपि भवितुम् अर्हति। तत्र लघुशब्दः अथवा लघुवाक्यं भवति चेत् तेन अपि ज्ञानम् अपि वर्धनं भवितुम् अपि अर्हति। इत्युक्ते एषा एका नूतनभाषा अस्ति इति भवन्तः चिन्तयितुम् अर्हन्ति एव। तेलुगुभाषासम्बन्धी एकं लघुशब्दः अथवा वाक्यं वदामि चेत्, वर्णमाला अथवा अक्षराणां शिक्षणं कारयामः चेत् अपि भाषायाः परिचयः अपि भवति एव।
मौखिक श्राविक प्रदान द्वारा मौखिक रूपेण वदामि श्रावणम् अपि नाम भवतः श्रवणं यथा भवेत् तदर्थमपि प्रयत्नं करोमि तेन अपि भाषा यः परिचयः भवति किन्तु गीतकविता द्वारा किं भवति परिचय भाषया सामान्यरूपेण न भवति सम्यक् विकल्पः अत्र प्रथम एव भवति एव परवर्ती प्रश्नः अस्ति युवलेखकानाम् आवश्यकतानुसारं शिक्षकः प्रतिक्रियां कुर्यात् तैः कृतानां व्याकरणत्रुटीनां विस्तृतप्रतिपुष्टिं दत्त्वा तैः सम्यक् कार्यं कृतमिति प्रशंसां कृत्वा तेषां कृतिभ्यः उद्धरणं कृत्वा विशिष्टटिप्पणीं च दत्त्वा अथवा त्रुटीनाम् उपेक्षां कर्तुं निर्दिश्य कक्षायां तेषाम् उत्तमलेखनार्थं सन्माननं कृत्वा इति पश्यन्तु एकवारं प्रश्नम् अवगच्छन्तु अत्र प्रश्नेषु उत्तरं भवति एव कश्चन युवलेखकः इत्युक्ते छात्रः उत्तमरूपेण किमपि लिखितवान् एव इदानीं तस्य मूल्याङ्कनं सञ्जातम् एव इदानीं भवतः दायित्वं किम् अस्ति तस्य मूल्याङ्कनं भवन्तः कथं करिष्यन्ति इति तेषाम् उत्साहवर्धनं भवान् कथं करिष्यति तैः कृतीनां व्याकरणत्रुटीनां विस्तृतप्रतिपुष्टिं दत्त्वा त्रुटीनां विषये यदि प्रतिपुष्टिं दद्मः चेत् सः पुनः न लिखिष्यति अतः अयं विकल्पः न भवति अतः सम्यक् विकल्पः भवति तैः सम्यक् कार्यं कृतमिति प्रशंसां कुर्मः प्रारम्भिकसमये तेषां कृतिभ्यः उद्धरणं कृत्वा विशिष्टटिप्पणीं च दद्मः तेषां कृतीनां विषये विशिष्टं टिप्पणीमपि दद्मः अतः अनेन ते इतोपि कार्यं कर्तुमपि प्रभवन्ति त्रुटीनाम् उपेक्षां कुर्मः स यत्र यत्र त्रुटिम् अकरोत् तत्र उपेक्षां कुर्मः न अयं विकल्पः न भवति एव कक्षायां तेषाम् उत्तमलेखनार्थं सन्माननं कुर्मः सन्मानं केवलं दद्मः चेत् तेनापि लाभः नास्ति अतः सम्यक् विकल्पः भवति द्वितीयविकल्पः एव तैः सम्यक् कार्यं कृतमिति प्रशंसां कुर्मः पुनश्च उद्धरणमपि विशेष टिप्पणीद्वारा अपि दद्मः एव परवर्ती प्रश्नः अस्ति सम्भाषणकौशलस्य गतिविधे आकलनसमये अधोलिखितेषु किं न आवश्यकम् इत्युक्ते सम्भाषणकौशलस्य भवन्तः आकलनं कर्तुम् इच्छन्ति स सम्भाषणक्षेत्रे कियत् सुदृढः अस्ति तदर्थं भवन्तः किं कुर्वन्ति किं न आवश्यकम् इति क्षम्यतां किं न आवश्यकम् इति पृच्छति एव सम्भाषणकौशलस्य गतिविधि आकलनसमये किं न आवश्यकम् अस्ति ध्वनीनां शब्दानाम् उच्चारणम् आवश्यकम् अस्ति अन्यथा तु सम्भाषणकौशलस्य मूल्याङ्कनं कर्तुं न प्रभवति एव सन्दर्भे आगतानां शब्दानाम् उचितरूपाणां प्रयोगः एतदपि आवश्यकम् अस्ति यथा वाक्ये किमपि वदन्ति यदि तद् अशुद्धं भवति चेत् अपि हानिः अस्ति अतः एतत् अयं विकल्पः द्वितीयविकल्पः अपि समीचीनः भवति एव शब्दकोशस्य उपयोगः सम्भाषणकौशले क्षेत्रे शब्दकोशस्य कदापि व्यवहारः न कुर्यात् एव अतः सम्यक् विकल्पः अत्र भवति शब्दकोशस्य उपयोगः इति भाषणे स्पष्टता भवितव्यः एव यदि स्पष्टता नास्ति चेत् अपि तत्र समस्या भवति अतः भाषणे स्पष्टता भवितव्या एव सम्भाषणकौशलस्य गतिविधि आकलनसमये अधोलिखितेषु शब्दकोशस्य उपयोगः न आवश्यकं भवति एव सम्यक् विकल्पः तृतीयविकल्पः एव भवति एव परवर्ती प्रश्नं प्रति गच्छामः 21 प्रश्नः अस्ति एव अधस्तनेषु किं भाषायाः अध्यापनस्य उद्देश्यं नास्ति भाषा अध्यापनस्य अधस्तनेषु किम् उद्देश्यं नास्ति इति प्रश्नं करोति अर्थ अवबोधसहितं पठने क्षमता आवश्यकमेव अयासपूर्णविचारणम् अभिव्यक्ति एतद् न आवश्यकमस्ति आयासपूर्वविचारणम् अभिव्यक्ति एतद् आवश्यकं न भवति यतोहि कश्चन बालः अत्यन्त आनन्देन सानन्देन जीवति अथवा स्वेच्छया किमपि वदति आयासजीवनं वदामः खलु सुखदायकं जीवनं तथैव विचारणम् अभिव्यक्ति तद् न आवश्यकं भवति एव श्रुतम् अवबोधने दक्षता नाम ये श्रुतवन्तः तत्र दक्षता अस्ति नास्ति तत्तु आवश्यकमस्ति एव सुसङ्गतलेखनस्य विकासे तदपि आवश्यकं भवति अतः भाषाशिक्षणस्य उद्देश्यं किं न भवति आयासपूर्वविचाराणाम् अभिव्यक्तिः एव अस्माकं मूलं लक्ष्यं नास्ति अतः सम्यक् विकल्पः एव द्वितीयविकल्पः एव भवति एव परवर्ती प्रश्नं पश्यामः का सा पद्धतिः यस्यां व्याकरणनियमानाम् उपरि साध्यनेन ध्यानं दीयते प्राधान्येन ध्यानं दीयते अनन्तरं च तद् आधारितानाम् उदाहरणानाम् उपरि नाम प्रारम्भिकसमये कस्य नाम कुत्र अधिकं नियमानाम् उपरि प्रारम्भिकसमये ध्यानं भवति अनन्तरं तद् आधारित उदाहरणानाम् उपरि इत्युक्ते अवगन्तुम् अर्हन्ति व्याकरणपाठनाय एव पद्धतिः अस्ति व्याकरणनियमान् प्रारम्भिकसमये व्याकरणनियमं पाठयति अनन्तरम् उदाहरणं पाठयति आगमनविद्धति निगमनपद्धति व्याकरण अनुवादपद्धति प्रत्यक्षपद्धति पश्यामः चेत् तत्र समुचितविकल्पः भवति एव द्वितीयविकल्पः एव निगमनपद्धति इति डेड्युकेट् मेथड् इति सम्यक् विकल्पः एव भवति एव परवर्ती प्रश्नं पश्यामः एव यतो आगमनपद्धतिमध्ये प्रारम्भिकसमये उदाहरणम् आगच्छति अनन्तरमेव नियमः आगच्छति व्याकरण अनुवाद विधि इत्युक्ते ट्रान्स्लेशन् मेथड् अस्ति भण्डारकरपद्धतिः इति उच्यते
प्रत्यक्षपद्धति इत्युक्ते डैरेक्ट् मेथड् एव अस्ति। सम्यक् विकल्प एव द्वितीयविकल्प एव भवति एव। परवर्ती प्रश्नः अस्ति विद्यार्थिनः भाषायाः अधिग्रहणं कुर्वन्ति साहाजिकविनिमयात्मकवातावरणे भाषायाः व्यवहारं कृत्वा भाषायाः संरचनायाः विश्लेषणं कृत्वा तस्याः भाषायाः साहित्यस्य अध्ययनं कृत्वा तस्याः भाषायाः प्रयुक्तानां संस्कृतिविषये एव ज्ञात्वा। मित्राणि पश्यामः चेत् तत्र समुचितविकल्पः भवति एव। विद्यार्थिनः भाषायाः अधिग्रहणं कुर्वन्ति साहाजिकविनिमयात्मकवातावरणे भाषायाः व्यवहारं कृत्वा इत्युक्ते तेषां व्यवहारनिमित्तं यत् मार्गः अस्ति अथवा यत् स्थानम् अस्ति तत्र यदि समुचितपरिवेशः भवति चेत् तत्र समस्या नास्ति एव। साहाजिकविनिमयात्मकवातावरणे तत्र तेषां मित्राणि भवन्ति, तत्र परिवारजनाः भवन्ति, अनेन भाषाग्रहणम् अत्यन्तं सरलं भवति। अतः समुचितविकल्पः अत्र भवति प्रथमविकल्पः एव। परवर्ती प्रश्नं पश्यन्तु सूक्ष्ममोटरकौशलस्य विकासाय किम् उत्कृष्टम् उदाहरणम् अस्ति। सूक्ष्ममोटरकौशलस्य विकासार्थं समुचितम् उदाहरणं किम् अस्ति। आरोहणं कूर्दनं लेखनं पठनम् इत्युक्ते छात्राणां मध्ये यत्किमपि ज्ञानमस्ति तस्य मूल्याङ्कनार्थं स कियत् पठितवान्, किं कृतवान्, कथं लिखति इत्यादि विषये रचनात्मककौशलस्य विकासार्थं समुचितम् उपायं किम् अस्ति। आरोहणाय वदामः वा वृक्षस्योपरि आरोहणं कुर्वन्तु, अनेन तेषां भाषाशिक्षणसम्बन्धीयकौशलानां मूल्याङ्कनं कर्तुं शक्नुमः वा न भवति। कूर्दनं वारं वारं कूर्दनाय अपि वदामः, यथा मर्कटाः कूर्दन्ति तथैव वदामः वा न, एतदपि न भवति। अतः सम्यक् विकल्पं पश्यामः चेत् तत्र समुचितविकल्पः भवति लेखनम् इति। लेखनकौशलस्य यदि विकासं कुर्मः छात्राणां सूक्ष्ममोटरकौशलस्य विकासं भवति एव। सूक्ष्ममोटरकौशलम् इत्युक्ते अवगच्छन्तु, एकवारम् अवबोधयामि। छात्राणां लेखनकौशलस्य ते कथं चिन्तयन्ति, किं लिखन्ति एतेषु विषयेषु चर्चा एव, अथवा लघु लघु कार्यं कर्तुम् अपि दद्मः, एतद् भवति सूक्ष्ममोटरकौशलम् एव। परवर्ती प्रश्नं पश्यामः। प्रश्नः बहुभाषिकवादतः एव वर्तते एव। बहुभाषिककक्षाविषये पूर्वमेव उक्तवान् एव। यत्र विविधः नाम क्षेत्रतः प्रान्ततः समागताः छात्राः भवन्ति, एकस्मात् प्रान्ततः समागताः छात्राः बहुभाषिककक्षामध्ये न भवन्ति। एकस्मिन् प्रान्तमध्ये यदि भिन्नभिन्नभाषाः सन्ति चेत् कदाचित् भवितुम् अर्हति, अन्यथा बहुभाषिकवाद इत्युक्ते भिन्नभिन्नप्रान्ततः समागताः छात्राणाम् एव बोधयति। बहुभाषिकवादस्य नाम प्रोत्साहनं ददाति एव। वायुफुल्लित कियत् दूरं डयितुं शक्नुवन्ति, नाम बेलून् कथं दूरं गच्छति तस्मिन् विषये बोधनम्, अथवा स्वभाषया शाकानां नामानि लिखत, किं भवतः पालितपशुः अस्ति, किं भवान् अक्षराणि लिखितवान् वा। पश्यन्तु बहुभाषिके इत्युक्ते छात्राणां विविधक्षेत्रतः समागतानां छात्राणां भिन्नभिन्नरूपेण अधिकाधिक नाम कथनस्य आवश्यकता अस्ति एव। वायुफुल्लित कियत् दूरं डयितुं गच्छति इत्यत् प्रश्नं भवति चेत् एकेन वाक्येन भवति। किं भवतः पालितपशुः अस्ति अथवा नास्ति, एकेन वाक्येन उत्तरम् आगच्छति। किं भवान् अक्षराणि लिखितवान् वा, एतदपि एकेन प्रश्नेन उत्तरम् आगच्छति। अतः सम्यक् विकल्पः इति पश्यामः चेत् तत्र स्वभाषया शाकानां नामानि लिखतु इत्युक्ते अनेन एव बहुभाषिकवादस्य एव अधिकाधिकप्रयोगः भवति एव। परवर्ती प्रश्नं पश्यामः। 26 प्रश्नः अस्ति निम्नतरकक्षासु अत्यन्त अनुप्रासिककवितानाम् उपयोगः क्रियते। प्रश्नः अस्ति निम्नतरकक्षासु अत्यन्त अनुप्रासिककवितानाम् उपयोगः क्रियते। निम्नतरकक्षासु किमर्थम् अत्यन्त अनुप्रासिककवितानाम् उपयोगः भवति। अनुप्रासिक इत्युक्ते आवश्यकतायुक्तकवितानाम् आवश्यकता किमर्थं भवति। सम्यक् विकल्पः अत्र भवति ताभिः विद्यार्थिनः लक्ष्यभाषां भाषयितुम् अवसरः प्राप्नुवन्ति। नाम लघु लघु कविता यथा ट्विङ्कल् ट्विङ्कल् लिटिल् स्टार् इत्यादि कविता यदि भवति चेत् ते किं जानन्ति, तेन एव स्वमातृभाषा कवितामपि वक्तुमपि अर्हन्ति। यथा उत्कलभाषा अस्ति टुआ टुई भाई भौनी, एतादृशं कवितानां पाठनेन गीतानां पाठनेन ते किं कुर्वन्ति, स्वस्य लक्ष्यभाषां द्वारा भाषितुमपि शक्नुवन्ति एव। परवर्ती प्रश्नं प्रति गच्छामः। एका शिक्षिका कक्षायां श्रवणसम्बन्धी गतिविधिं कारयितुं निश्चयं कृतवती। सा चर्चारूपाणां गतिविधीनां योजनं करोति। कांश्चन गूढप्रश्नान् पृष्ट्वा छात्रान् श्रोतुं नियोजयति। तेषां रुचिः चर्चा च वर्धयति। एताः प्रस्तुतयः सन्ति। नाम एका शिक्षिका अस्ति, यः किं करोति, श्रवणसम्बन्धीयगतिविधिं कारयितुं निश्चितं कृतवती। अतः सा किं करोति, चर्चारूपाणां गतिविधीनां योजनं करोति, चर्चानिमित्तं सा व्यवस्थां करोति। कांश्चन गूढप्रश्नान् पृष्ट्वा केचन प्रश्नान् पृच्छति, अनन्तरं छात्रान् श्रोतुं नियोजयति, अनन्तरं तान् प्रश्नान् श्रोतुमेव प्रेषयति। तेषां रुचिं चर्चां च वर्धयति। इत्युक्ते एकं बिन्दुं ददाति नारीशिक्षा इति विषये केचन प्रश्नान् सः पृच्छति इदानीम्, अनन्तरं
छात्राः आगच्छति भवन्तः इदानीम् एतस्मिन् विषये चर्चां कुर्वन्तु इति वदति। एतादृशी प्रक्रिया किम् उच्यते एव पश्यामः चेत् अत्र समुचितविकल्पः भवति श्रवणपूर्वगतिविधयः इति। इत्युक्ते श्रवणात् पूर्वं यद् कार्यं चलति अभवत् एव तदेव उच्यते एव। इत्युक्ते चर्चासमये श्रवणं भविष्यति, अतः ततः पूर्वं यद् कार्यम् अस्ति तदेव उच्यते अत्र। परवर्ती प्रश्नं प्रति गच्छामः। भाषाकक्षायां चित्राणां विज्ञापनानां प्रयोगविषये अधोलिखितेषु का उक्तिः न समीचीना। नाम चित्राणां विज्ञापनानां प्रयोगविषये अधोलिखितेषु का उक्तिः न समीचीना। एतेन चित्राणाम् अवलोकनार्थं बालेभ्यः अवसरः लभ्यते। चित्र अस्ति चेत् चित्राणाम् आवश्यकता अस्ति, चित्राणां तु दर्शनं छात्राः करिष्यन्ति एव, अवसरः तु लभ्यते एव। एतेन बालेभ्यः स्वकीयम् अभिव्यक्तिं कर्तुं चित्राणाम् आधारेण लेखितुं च अवसरः लभ्यते। चित्रं दृष्ट्वा ते लेखितुमपि पारयन्ति, अतः अयं विकल्पः अपि समीचीनः अस्ति। एतेन बालैः काल्पनिकजगति तथा च कक्ष्यां तेषां सर्जनात्मक कृतं स्थानं प्राप्यते। इत्युक्ते बालानां काल्पनिकसंसारे एव तस्य यत् काल्पनिकजगति अस्ति तत्रापि गन्तुम् अर्हन्ति, रचनात्मकविकासम् अपि भवति एव। तेभ्यः श्रवणकौशलस्य विकासार्थम् एतेन लभ्यते एव। अयं विकल्पः असमीचीनं भवति। नाम चित्राणां दर्शनं द्वारा श्रवणकौशलं न भवति। चित्राणां दर्शनं किं भवति, एकम् अस्ति अस्माकं चित्राणां दर्शनम् उच्यते दृश्यसामग्री, अत्र श्रव्य नास्ति। श्रवणकौशलस्य विकासाय श्रव्यसामग्रीणाम् आवश्यकं भवति, अतः सम्यक् विकल्पः अत्र भवति। त्रेभ्यः श्रवणकौशलस्य विकासार्थम् अवसरः एतेन लभ्यते। अयं विकल्पः समीचीनं भवति अत्र एव। परवर्ती प्रश्नं प्रति गच्छामः। नवविंशतितमः प्रश्नः एव। ऊर्ध्वगामी साक्षरतास्तरे किम् आवश्यकम्। अक्षराणां निर्माणम् अपि लेखनवर्गे स्वीक्रियते। शब्दानां लेखनं, वाक्यानां निर्माणं, चित्राङ्कनम्। ऊर्ध्वगामी साक्षरतास्तर इति पश्यामः चेत् तत्र समुचितविकल्पः भवति एव। ऊर्ध्वगामी साक्षरतास्तर उच्यते अक्षराणां निर्माणम् अपि लेखनवर्गे स्वीक्रियते एव। परवर्ती प्रश्नं पश्यामः। विद्यार्थिनः भाषायाः व्यवहारस्य आकलनार्थं निम्नलिखितेषु किं सर्वाधिकं महत्त्वपूर्णम्। विद्यार्थिनां भाषायाः आकलननिमित्तं सर्वाधिकं महत्त्वपूर्णं किम् अस्ति एव। पश्यन्तु, विद्यार्थिनां भाषायाः आकलनम् अस्ति एव। यदि लेखनस्य आकलनम् अस्ति चेत् लेखनकौशलस्य विकासं निमित्तं तत्र स्वेच्छया एव किमपि लेखितुं भवन्तः आदेशं दातुम् अर्हन्ति एव। किन्तु भाषाक्षेत्रे वदति, अतः समुचितविकल्पः अत्र भवति वार्तालापः इति एव। यतो हि चित्राङ्कनसूची चिह्नाङ्कसूची चेक् लिस्ट् दद्मः चेत् न भवति। मूल्यांकन आधारित श्रेणी रेटिंग स्केल दद्मः अपि न भवति। पोर्टफोलियो अपि न भवति। ज्ञानात्मकक्षेत्रे ते आवश्यकाः सन्ति, किन्तु भाषाक्षेत्रे इति अस्ति। नाम भाषायाः व्यवहारं कियत् ते कर्तुम् अर्हन्ति एतत् ज्ञातुम् आवश्यकमस्ति चेत् वार्तालापं कर्तुमेव आदेशं प्रयच्छन्तु। वार्तालापद्वारा वयं ज्ञातुं पारयामः तेषां कियत् ज्ञानमस्ति भाषाक्षेत्रे इति। मित्राणि, एतदेव अद्यतन सत्रम् आसीत्, यत्र मोक् टेस्ट् मध्ये वयं केवलं संस्कृतभाषामनोविज्ञानं पुनश्च शिक्षणपद्धतीनां सम्पर्के आलोचनां कृतवन्तः। इतोपि एकं तत्र नाम आयोजनं कुर्मः, यत्र व्याकरणसम्पर्कीयप्रश्नाः भविष्यन्ति, तत्र इतोपि किञ्चित् वयम् अभ्यासं कुर्मः। तावत्पर्यन्तं विरमामि मित्राणि। तत्र व्याकरणसम्पर्कीय पुनश्च संस्कृतसाहित्य इतिहाससम्पर्कीयप्रश्नानां सम्पर्के चर्चां कुर्मः। मिलामः तत्र। विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि।